शिवरक्षास्तोत्रम् चरितम् देवदेवस्य महादेवस्य पावनम् अपारम् परमोद्धारम् चतुर्वर्गस्य साधनम् गौरीविनायकोपेतम् पञ्चवक्त्रम् त्रिनेत्रकम् शिवम् ध्यात्वा दशभुजम् शिवरक्षाम् पठे नरः गङ्गाधरः शिरः पातु बालमरधेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणम् पातु पुरारातिर्मुखम् पातु जगत्पतः जिह्वाम् भागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठम् स्कन्दौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयम् शङ्करः पातु जठरम् गिरिजापतः नाभिम् मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्भरः सक्थिनी पातु धीनारत शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वङ्घानि सदाशिवः एतां शिवबलोपेतां रक्षां जहासु कृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापनुयात् गृहे भूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेधं कवचं पार्वतीपतेः भक्त्याभिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय जोगीन्द्रो याज्ञवल्क्यस्तथा लिखित् इति श्रीयाज्ञवल्क्य प्रोक्तम् शिवरक्षास्तोत्रम् शिवरक्षास्तोत्रम् चरितम् देवदेवस्य महादेवस्य पावनम् अपारम् परमोद्धारम् चतुर्वर्गस्य साधनम् गौरीविनायकोपेतम् पञ्चवक्त्रम् त्रिनेत्रकम् शिवम् ध्यात्वा दशभुजम् शिवरक्षाम् पठे नरः गङ्गाधरः शिरः पातु बालमरधेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणम् पातु पुरारातिर्मुखम् पातु जगत्पतः जिह्वाम् भागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठम् स्कन्दौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयम् शङ्करः पातु जठरम् गिरिजापतः नाभिम् मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्भरः सक्थिनी पातु धीनारत
शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वङ्घानि सदाशिवः एतां शिवबलोपेतां रक्षां जहासु कृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापनुयात् गृहे भूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेधं कवचं पार्वतीपतेः भक्त्याभिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय जोगीन्द्रो याज्ञवल्क्यस्तथा लिखित् इति श्रीयाज्ञवल्क्य प्रोक्तम् शिवरक्षास्तोत्रम् शिवरक्षास्तोत्रम् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोद्धारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गङ्गाधरः शिरः पातु बालमरधेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतः जिह्वां भागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्भरः सक्थिनी पातु धीनारत शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वङ्घानि सदाशिवः एतां शिवबलोपेतां रक्षां जहासु कृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापनुयात् गृहे भूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेधं कवचं पार्वतीपतेः भक्त्याभिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय जोगीन्द्रो याज्ञवल्क्यस्तथा लिखित् इति श्रीयाज्ञवल्क्य प्रोक्तम् शिवरक्षास्तोत्रम्।